पार्वतीपतये हर हर महादेव जगदम्बा महाराज्ञी की ओम पूर्णा पश्चादोद पूर्णा परस्तादो मध्यद पौर्णमासी तस्यां देवा अधिसंवदन्तः सजोषा आप्यायन्ते दुरितानि विश्वा ॐ हर नमः पार्वतीपतये हर हर महादेव हर जगदम्बा महाराज्ञी की नर्य प्रजां मे गोपाया अमृतत्वाय जीवसे जातां च निष्यवर्णां च अमृते सत्ये प्रतिष्ठिता अधर्वभिदं मे गोपाया रसमन्नमिहायुषे अदभयोषि तदनो अवेशन्नः पितुं कृणो जगृत्य भजोन्मे गोपाया दिपादो ये चतुष्पदः अष्टाशभाष्टयजिहाग्ने एकैकशभाः शुभाः सप्रथसभां मे गोपाया एकसख्याः सभासदः आदिन्द्रियावदः कुरु वर्तमायुरुपासता हे बुद्धिः मन्त्रं मे गोपाया श्रीरमृता सदा मानो हि गुंसेज्जातवेदो कामस्त्वं पुरुषं जगतो सम्राजं च विराजं च भिष्णीर्याजनो गृहे मुखे तयामासकं सृजामसि मंगलानि भवन्तु नित्यत्वेरस्तु नित्यमङ्गलानि भवन्तु हर नमः पार्वतीपतये हर हर महादेव हर जगदम्बा महाराज्ञी की అందరూ చెప్పండి జై జగదంబే భక్తవత్సలే